ॐ श्री स्वधास्तोत्र ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभे श्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां च लभेत् साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलं प्रदा। बहिर्गच्छ मनमनसः पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्या त्वं नित्यस्वरूपासि गुणरूपासि सुवृते आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव। स्वस्तिश्च नमः स्वः स्वधा तं दक्षिणा तथा निरूपिता चतुर्वेदे षड्प्रशस्ताश्च कर्मिणाम्। पुरासीस्त्वं स्वधा गोपी गोलोके राधिका सखी धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि ततस्तौ च सहसा सन्ध्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः सस्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभे श्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां च लभेत् साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलं प्रदा। बहिर्गच्छ मनमनसः पितॄणां तुष्टिहेतवे
सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्या त्वं नित्यस्वरूपासि गुणरूपासि सुवृते आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव। स्वस्तिश्च नमः स्वः स्वधा तं दक्षिणा तथा निरूपिता चतुर्वेदे षड्प्रशस्ताश्च कर्मिणाम्। पुरासीस्त्वं स्वधा गोपी गोलोके राधिका सखी धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि ततस्तौ च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभे श्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां च लभेत् साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलं प्रदा। बहिर्गच्छ मनमनसः पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्या त्वं नित्यस्वरूपासि गुणरूपासि सुवृते आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव। स्वस्तिश्च नमः स्वः स्वधा तं दक्षिणा तथा निरूपिता चतुर्वेदे षड्प्रशस्ताश्च कर्मिणाम्। पुरासीस्त्वं स्वधा गोपी गोलोके राधिका सखी धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि ततस्तौ च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्।
स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभे श्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां च लभेत् साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलं प्रदा। बहिर्गच्छ मनमनसः पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्या त्वं नित्यस्वरूपासि गुणरूपासि सुवृते आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव। स्वस्तिश्च नमः स्वहा स्वधा तं दक्षिणा तथा निरूपिता चतुर्वेदे षड्प्रशस्ताश्च कर्मिणाम्। पुरासीस्त्वं स्वधा गोपी गोलोके राधिका सखी धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि ततस्तौ च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभे श्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां च लभेत् साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलं प्रदा। बहिर्गच्छ मनमनसः पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे।
नित्या त्वं नित्यस्वरूपासि गुणरूपासि सुवृते आविर्भावस्तिरो भावः सृष्टौ च प्रलये तव स्वस्तिश्च नमः स्वः स्वधा तं दक्षिणा तथा निरूपिता चतुर्वेदे षड्प्रशस्ताश्च कर्मिणाम् पुरासीस्त्वं स्वधा गोपी गोलोके राधिका सखी धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि ततस्तौ च सहसा सद्यः स्वधा साविर्बभूवः तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत् स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत् स्वधा स्वधा स्वधत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभे श्राद्धशतानां च पुण्यमेव न संशयः स्वधा स्वधा स्वधत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां च लभेत् साध्वीं पुत्रं गुणान्वितं पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलं प्रदा बहिर्गच्छ मनमनसः पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे नित्या त्वं नित्यस्वरूपासि गुणरूपासि सुवृते आविर्भावस्तिरो भावः सृष्टौ च प्रलये तव स्वस्तिश्च नमः स्वः स्वधा तं दक्षिणा तथा निरूपिता चतुर्वेदे षड्प्रशस्ताश्च कर्मिणाम् पुरासीस्त्वं स्वधा गोपी गोलोके राधिका सखी धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि ततस्तौ च सहसा सद्यः स्वधा साविर्बभूवः तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत् स्वधोच्चारणमात्रेण
तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभे श्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां च लभेत् साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलं प्रदा। बहिर्गच्छ मनमनसः पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्या त्वं नित्यस्वरूपासि गुणरूपासि सुवृते आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव। स्वस्तिश्च नमः स्वहा स्वधा तं दक्षिणा तथा निरूपिता चतुर्वेदे षड्प्रशस्ताश्च कर्मिणाम्। पुरासीस्त्वं स्वधा गोपी गोलोके राधिका सखी धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि ततस्तौ च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभे श्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां च लभेत् साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलं प्रदा। बहिर्गच्छ मनमनसः पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्या त्वं नित्यस्वरूपासि गुणरूपासि सुवृते
आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव स्वस्तिश्च नमः स्वः स्वधातं दक्षिणा तथा निरूपिता चतुर्वेदे षड्प्रशस्ताश्च कर्मिणाम् पुरासीस्त्वं स्वधा गोपी गोलोके राधिका सखी धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि ततस्तौ च सहसा सद्यः स्वधा साविर्बभूवः तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत् स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत् स्वधा स्वधा स्वधत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभे श्राद्धशतानां च पुण्यमेव न संशयः स्वधा स्वधा स्वधत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां च लभेत् साध्वीं पुत्रं गुणान्वितं पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलं प्रदा बहिर्गच्छ मनमनसः पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे नित्या त्वं नित्यस्वरूपासि गुणरूपासि सुवृते आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव स्वस्तिश्च नमः स्वः स्वधातं दक्षिणा तथा निरूपिता चतुर्वेदे षड्प्रशस्ताश्च कर्मिणाम् पुरासीस्त्वं स्वधा गोपी गोलोके राधिका सखी धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि ततस्तौ च सहसा सद्यः स्वधा साविर्बभूवः तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत् स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो
वाजपेयफलं लभेत्। स्वधा स्वधा स्वधत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभे श्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां च लभेत् साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलं प्रदा। बहिर्गच्छ मनमनसः पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्या त्वं नित्यस्वरूपासि गुणरूपासि सुवृते आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव। स्वस्तिश्च नमः स्वहा स्वधा तं दक्षिणा तथा निरूपिता चतुर्वेदे षड्प्रशस्ताश्च कर्मिणाम्। पुरासीस्त्वं स्वधा गोपी गोलोके राधिका सखी धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि ततस्तौ च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभे श्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां च लभेत् साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलं प्रदा। बहिर्गच्छ मनमनसः पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्या त्वं नित्यस्वरूपासि गुणरूपासि सुवृते आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव।
स्वस्तिश्च नमः स्वः स्वधातं दक्षिणा तथा निरूपिता चतुर्वेदे षड्प्रशस्ताश्च कर्मिणाम् पुरासीस्त्वं स्वधा गोपी गोलोके राधिका सखी धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि ततस्तौ च सहसा सद्यः स्वधा साविर्बभूवः तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत् स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत् स्वधा स्वधा स्वधत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभे श्राद्धशतानां च पुण्यमेव न संशयः स्वधा स्वधा स्वधत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां च लभेत् साध्वीं पुत्रं गुणान्वितं पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलं प्रदा बहिर्गच्छ मनमनसः पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे नित्या त्वं नित्यस्वरूपासि गुणरूपासि सुवृते आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव स्वस्तिश्च नमः स्वः स्वधातं दक्षिणा तथा निरूपिता चतुर्वेदे षड्प्रशस्ताश्च कर्मिणाम् पुरासीस्त्वं स्वधा गोपी गोलोके राधिका सखी धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि ततस्तौ च सहसा सद्यः स्वधा साविर्बभूवः तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्।